ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्म कर्म समाधिना। Before meal prayers, we thank you, gracious Lord. We thank you, gracious Lord, for health and food, for health and food, for health and food, for health and food, for love and care, for love and care, for love and care, for love and care, for every gift, for every gift. your goodness sends. Amen. Amen. Thank you, God. ब्रह्म कर्म समाधिना अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। ॐ शान्ति शान्ति शान्तिः। ब्रह्मार्पणम् ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्म कर्म समाधिना। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्।